वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च विनिवेदयामि। इदं त्रयोदशपत्रं पाठ्यः ग्रन्थः लघुशब्देन्दुशेखरः कारक प्रकरणम्। अद्य आलोच्य विषय भवति सूत्रद्वयम्। स्वतन्त्रः कर्ता साधकतमं करणम् इति संज्ञाद्वयम् आधृत्य चर्चा करिष्यते। पाठस्य मुख्यांशाः एवं भवन्ति। स्वतन्त्रस्य लक्षणं कर्तुः विवक्षाधीनत्वं, निजन्तस्थले कर्तुः प्रयोज्यकर्तरि स्वातन्त्र्य निरूपणं, प्रकृष्टत्व निरूपणं, तमग्रहणस्य फलम्। नेक्स्ट, आदौ उपक्रमः। स्वतन्त्रः कर्ता इति सूत्रम् आधृत्य आदौ चर्चा करिष्यते। व्याकरण न्याय मीमांसादि शास्त्रेषु कर्तृविषये महान् विचारो दृश्यते। एवं च स्वस्वपक्षमाश्रित्य बहूनि लक्षणानि प्रदर्शितानि। क्रुधातुः कर्तरि त्रिच् प्रत्यये निष्पन्नोऽयं शब्दः, अर्थात् करोति यः सः कर्ता। करोति क्रियां निष्पादयति इति अर्थः। षट्कारकान्तर्गत कारक विशेषः। अतः यः करोति सः कर्ता इति सर्ववर्मा वदति। कृत्याश्रयः कर्ता, क्रियानुकूल कृतिमत्वं, चेतनांतर व्यापार व्यवधाने धात्वर्थ निष्पादकः चेतनः, कर्म करणादिकारक चक्र प्रयोक्ता, धात्वर्थ व्यापाराश्रयः इत्यादीनि बहूनि लक्षणानि विभिन्नेषु ग्रन्थेषु प्राप्यन्ते। करोति, सृजति, चतुर्दश भुवनानि यः सर्वलोकस्रष्टा इत्यपि अवगम्यते। आदौ सूत्रार्थः विवेच्यते। पाणिनिना कर्तृसंज्ञा विधानार्थं स्वतन्त्रः कर्ता इति सूत्रं प्रणीतम्। स्वतन्त्रः शब्दोऽयं बहुव्रीहि समासे वर्तते। स्वं तन्त्रं यस्य स स्वतन्त्रः इति। स्वतन्त्र शब्दस्य अर्थत्रयं व्युत्पादयितुं शक्यते। वितानाः तन्तवः तन्त्रम् इति उच्यते। अतः तन्तुवायस्य स्वतन्त्र शब्दवाच्यत्वम् अस्ति। द्वितीयं भवति साधारण द्रव्ये पुरुषे च स्वतन्त्र शब्दो वर्तते। यथा साधारणं भवेत् तंत्रं, स्वं धनं तंत्रं साधारणम् अस्य स्वतन्त्र। तृतीयं भवति अस्ति च प्रधानवचनः स्वतन्त्र शब्दः। यथा स्वशब्दः आत्मवाची, स्व आत्मा तंत्रं प्रधानम् अस्य स्वतन्त्र। यदि प्रथमार्थः स्वीक्रियते तर्हि तन्तुवायस्य एव कर्तृसंज्ञा स्यात्। यद्यपि तन्तुवायो भवति भुङ्क्ते इत्यादौ तन्तुवायस्य कर्तृसंज्ञा इष्यते, तथापि विशेषविहितत्वात् अपादानादिशास्त्र विषयेपि सा कर्तृसंज्ञा प्राप्नोति। यथा तन्तुवायात् गृह्णाति इत्यत्र। परन्तु ब्राह्मणो अधीत इत्यादौ च
ब्राह्मणादेः न प्राप्नोति। द्वितीय पक्षेपि अपादानादि विषये कर्तृसंज्ञा प्राप्नोति। अतः प्रधान वचनः स्वतंत्र शब्दः इति तृतीयार्थः स्वीकरणीयः। एवंच अन्य अनधीनत्व रूप प्रधानार्थकः स्वतंत्र शब्दः अत्र कारकाधिकारो वर्तते। तेन क्रियाजनने स्वतंत्रः इति अर्थः लभ्यते। कर्मादिकारकाणां क्रियाजनने न स्वातंत्र्यं कर्तृव्यापार परतंत्रत्वात्। देवदत्तः तण्डुलं पचति इति वाक्ये देवदत्तः फुत्कारादि व्यापारं करोति। अतः विक्लिति अनुकूल व्यापारे देवदत्तः स्वतंत्रः। एवंच कर्मादिकारक निष्ठ क्रियायाः पारतंत्र्यम् अस्ति। अतः क्रियायां स्वातंत्र्येण विवक्षितो अर्थः कर्ता स्यात् इति सूत्रार्थः प्रतिपादितः दीक्षितेन। कर्तुः विवक्षाधीनत्वं विविच्यते। सिद्धांत कौमुद्यां वृत्तौ स्वातंत्र्येण विवक्षितो अर्थः कर्ता इति उक्तम्। अत्र विवक्षित शब्दः प्रदत्तः। विवक्षातः कारकाणि भवन्ति इति नियमो अस्ति। अतः विवक्षाधीनं स्वातंत्र्यम् इति स्वीकृतम्। विवक्षितो अर्थः इत्यत्र विवक्षाधीनत्वं कर्तृत्व कर्मत्वादिकं न हि निश्चप्रचम् इति। यदा विवक्षाधीनं स्वातंत्र्यम् इति स्वीक्रियते तदा आत्मानम् आत्मना हन्ति, सृजति आत्मानम् आत्मना इत्यादौ एकस्य आत्मनः कर्तृत्वं कर्मत्वं करणत्वं च सिद्धं भवति। अत्र एकस्य एव आत्मनः विवक्षारूपैः भेदे परिकल्पिते कर्मत्वं कर्तृत्वं करणत्वं च युगपत् उपजायते। व्यापारवान् आत्मा हन्तीत्यस्य कर्ता स एव आत्मा हनन क्रिया विषयत्वं प्राप्तम् अतः कर्म सौकर्यातिशय विवक्षया हनन क्रियायां शस्त्रादि व्यापारस्य निरासे आत्मनः करणत्वं सिद्ध्यति। नहि एकस्य वस्तुनः युगपत् विरुद्ध अनेक रूपता निश्चेतुं शक्यते। वस्तुतः एतादृशाः प्रयोगाः वास्तवे कारक व्यवहारे आश्रियमाणे एव संघटन्ते। असत्या अपि कारक शक्तेः अध्यारोपेण विवक्षा संभवति। अतः विवक्षातः कारकाणि भवन्ति इति वचनं सर्वैः आचार्यैः महर्षिभिः स्वीकृतम्। कर्तुः स्वातन्त्र्यस्य लक्षणं प्रस्तूयते। वैयाकरणानां मते फलं व्यापारश्च धात्वर्थः आश्रयः तिङ्गर्थः अर्थात् फलाश्रयः व्यापाराश्रयश्च तिङ्गर्थः। फलाश्रयः कर्म व्यापाराश्रयः कर्ता। स्थालिस्थे यत्ने पचिना कथ्यमाने स्थाली स्वतंत्रा इति कारकसूत्रस्थं भाष्यम् अत्रार्थ प्रमाणम्। भाष्ये यत्न शब्देन व्यापार सामान्यं गृह्यते। यस्य व्यापारो धातुना अभिधीयते स एव असौ स्वतन्त्रः इति। व्यापाराश्रयत्वं स्वातन्त्र्यम् इति लक्षण प्रदर्शने दोषः भवति इति शंका। यदि व्यापाराश्रयत्वं स्वातन्त्र्यम् इति उच्यते तर्हि
सर्वेषां कारकाणां स्वस्व व्यापार द्वारैव प्रधान क्रिया निष्पादकत्वं भवति। अतः सर्वेषां कर्तृत्वापत्तिः स्यात्। यदि धात्वर्थ व्यापाराश्रयत्वं स्वातन्त्र्यम् इति स्वीक्रियते तर्हि अग्नेः माणवकं वारयति इत्यादौ माणवकस्यापि धात्वर्थ संयोगानुकूल व्यापाराश्रयतया कर्तृत्वापत्तिः स्यात्। एवं प्रकारेण दोषः प्रदर्शितः। कुत्र? न व्यापाराश्रयत्वं स्वातन्त्र्यम् इति लक्षण स्वीकारे। दीक्षितमतेन स्वातंत्र्य लक्षणं प्रस्तूयते। दीक्षितमते प्रधान धात्वर्थाश्रयत्वं स्वातंत्र्यं प्राधान्यं च कारकांतर प्रयोज्यत्वेन अविवक्षितम्। धात्वर्थाश्रयत्वमात्र उक्तौ चैत्रः तण्डुलं पचति इत्यादौ धात्वर्थ फलाश्रये तण्डुलादौ अतिव्याप्तिः स्यात्। अतः लक्षणे प्रधान शब्दस्य निवेशः कृतः दीक्षितेन। दीक्षितमतेपि दोषः आगच्छति, तस्य दोषस्य प्रदर्शनं क्रियते। यदि प्रधान धात्वर्थाश्रयत्वं स्वातन्त्र्यम् इति कथ्यते तदा कर्म प्रत्यय स्थले पक्वः तण्डुल देवदत्तेन इति वाक्ये फलस्य एव प्राधान्यात् व्यापारस्य अप्राधान्यात् व्यापाराश्रयस्य देवदत्तस्य कर्तृसंज्ञा न स्यात् इति दोषः प्रदर्शितः। नागेशमते स्वातंत्र्य लक्षणं विविच्यते। कर्तृप्रत्यय समविव्याहारे प्रधान धात्वर्थ व्यापाराश्रयत्वं स्वातंत्र्यम् इति नागेशेन उक्तम्। कर्म प्रत्यय स्थले देवदत्तादेः कर्तृसंज्ञा विधानाय कर्तृप्रत्यय समविव्याहारे इति नागेशेन उक्तम्। निजन्तस्थले प्रयोज्य कर्तरि स्वातंत्र्यं नास्ति इति शंका। चैत्रः काष्ठे हि पचति इत्यत्र कर्तृसंज्ञा विधाने करणादीनामिव प्रयोजक सन्निधाने प्रयोज्यस्य तदधीनत्वेन स्वातंत्र्यं नास्ति, तेन कर्तृसंज्ञा न प्राप्नोति। अर्थात ऋजन्तवाक्ये प्रयोज्य व्यापारस्य विशेषणत्वम् अप्रधानत्वम् अस्वातंत्र्यम् एवं च देवदत्तेन यज्ञदत्तः पाचयति इति वाक्ये प्रयोज्य कर्तरि देवदत्ते कर्तृसंज्ञा न प्राप्नोति इति शंका। अत्र समाधानं क्रियते। वस्तुतः णीच् प्रत्ययस्य न द्योतकत्वं, परन्तु द्वितीय व्यापार वाचकत्वम् एव अंगीकृतम्। धात्वर्थ व्यापाराश्रयत्वेन प्रयोज्यस्य निजर्थ व्यापाराश्रयत्वेन प्रयोजकस्य च स्वस्व व्यापारं प्रति स्वातंत्र्यमस्ति। अतः देवदत्तेन यज्ञदत्तः पाचयति इति वाक्ये विक्लिति अनुकूल व्यापाराश्रयत्वं कुत्र वर्तते? प्रयोज्ये देवदत्ते वर्तते। निजंत व्यापाराश्रयत्वं प्रयोजके यज्ञदत्ते विद्यते। गतिबुद्धि सूत्रेण
प्रयोज्यस्य न कर्मत्वं तेन प्रयोज्ये कर्तरि अर्थात देवदत्त पदे अनुक्ते कर्तरि तृतीया भवति तथा देवदत्तेन इति। अत्रार्थे भाष्य प्रमाणं प्रस्तूयते। प्रयोजक सन्निधाने प्रयोज्यस्य तदधीनत्वेन अस्वातन्त्र्यात् कर्तृसंज्ञा न प्राप्नोति इति आशंक्य यदि प्रेषितो वशौ न करोति स्वतन्त्रशौ भवति इति उक्त्वा प्रयोज्यस्य स्वातंत्र्यं साधितं पतंजलिना। अर्थात यदि प्रयोजक कर्ता प्रयोज्यम प्रेषयति कदाचित स न करोति एवं च यद अयं परतंत्रः स्यात् सर्वथा कुर्यात् एव परंतु कदाचित प्रयोज्यकर्ता तत् न करोति अतः तस्य स्वातंत्र्यम् अस्ति इति प्रतीयते। नागेशस्य सिद्धान्तितं स्वातंत्र्यलक्षणं विविच्यते। नागेशेन मंजुषायां तद्धात्वर्थीय कारक चक्र प्रयुक्तृत्वं स्वातंत्र्यम् इति उक्तम्। तद्धात्वर्थ संबंधी पचाद्यर्थ विहृत्यादि प्रयोजकं यत्कारक चक्रम काष्ठस्थाली तंडुलादि सकल कारकम तत्प्रयोक्तृत्वम् इति अर्थः। अत्रार्थे भाष्यवचनं प्रमाणत्वेन प्रस्तौति नागेशः। तथा हि भाष्ये कथं ज्ञायते कर्ता प्रधानमिति यत् सर्वेषु कारकेषु सन्निहितेषु कर्ता प्रवर्तयिता भवति। अर्थात प्रकृत क्रिया निष्पादन समर्थेषु सर्वेषु कारकेषु सन्निहितेषु अपि तेषां मध्ये यः सर्वाणि कारकाणि प्रवर्तयति स कर्ता। अतः कारक चक्र प्रयुक्तृत्वं स्वातंत्र्यम् इति उद्यते प्रतिपादितं नागेशेन। स्वे इच्छाधीन प्रवृत्ति निवृत्तिकत्वम् अपि स्वातंत्र्यम् इति अपरं स्वातंत्र्य लक्षणम् उद्यते प्रदर्शितम्। प्रवृत्तिश्च निवृत्तिश्च प्रवृत्ति निवृत्ति स्वे इच्छाधीने प्रवृत्ति निवृत्ति यस्य इति अर्थः। वस्तुतः नागेशेन प्रतिपादितम् इदं लक्षणद्वयं न भिन्न फलकम्। अतः स्वतंत्रः कर्ता इति सूत्रे लघु शब्देन्दुशेखरे स्वक्रियाकारक प्रवर्तकत्वं स्वातंत्र्यम् इति एकरूपम् एव स्वातंत्र्य लक्षणं समुपस्थापितम्। लक्षणमिदं चेतने अनारोपितम् अर्थात वास्तविकम् अचेतने च आरोपितम्। इत्थं स्वतंत्रः कर्ता इति सूत्र विषये व्याख्यानम् उपस्थापितम्। अधुना पाठस्य सारांशः उपस्थाप्यते। स्वतंत्रः कर्ता इति कर्तृसंज्ञा विधायकं सूत्रम्। अत्र सूत्रे प्रधानवचनः स्वतंत्र शब्दः। कारकाधिकारात् क्रियाजनने यः स्वतंत्रः स कर्ता इति अर्थः। विवक्षातः कारकाणि भवन्ति अतः स्वातंत्र्येण विवक्षितो अर्थः कर्ता इति दीक्षितेन उक्तम्। स्वातंत्र्यस्य
विवक्षाधीनत्वात् आत्मानम् आत्मना हन्ति इत्यत्र एकस्यैवात्मनः कर्तृत्वं कर्मत्वं करणत्वं च सिद्धम् व्यापाराश्रयत्वं स्वातन्त्र्यम् इति पक्षे सर्वेषां कारकाणां कर्तृत्वापत्तिः स्यात्। प्रधानधात्वर्थाश्रयत्वं स्वातन्त्र्यम् इति पक्षे कर्म प्रत्ययस्थले दोषः प्रसज्यते। पक्वः तण्डुलः देवदत्तेन इति वाक्ये देवदत्तस्य कर्तृसंज्ञा न स्यात्। अतः कर्तृप्रत्यय समविव्याहारे प्रधानधात्वर्थाश्रयत्वं स्वातन्त्र्यम् इति पक्षे न दोषः। प्रयोज्यकर्तृरपि स्वातन्त्र्यमस्ति। स्वक्रियाकारक प्रवर्तकत्वं स्वातन्त्र्यम् इति नागेशेन सिद्धान्तितम्। अधुना यत् द्वितीयं सूत्रं साधकतमं करणम् इति तद्विषये आलोच्यते। आदौ उपक्रमः। वैयाकरणानां मते करणतृतीयायाः आश्रय व्यापारौ अर्थौ। अयम् अर्थः साधकतमं करणम् इति सूत्रात् लभ्यते। तमवर्थः प्रकर्षः। स च प्रकर्षः कारकान्तरपेक्षया न तु करणान्तरपेक्षया व्यापारवत्कारणं करणम् इति लक्षणम् अस्माभिः प्रदर्शितम्। कौण्डभट्टस्य मते करणं विवक्षाधीनम्, अतः स्थल्यापच्यते इत्यत्र निश्चिताधिकरणत्वेपि स्थले शीघ्रतरपाकसाधनत्वेन अनुभवति वैवक्षितं करणम्। इतः पूर्वं मया उक्तं कारकप्रकरणे विवक्षाधीनत्वम् अस्माभिः स्वीकृतं। कारकाणि विवक्षाधीनानि सन्ति इति। एवं च एकस्मिन् वस्तुनि विवक्षाभेदेन कर्तृत्वं करणत्वं च संभवति। नागेशस्य मते करणत्वं च करणताशक्तिमत्वं सा च शक्तिः व्यापार व्यवधानेन क्रियानिष्पत्तिः क्रियते असौ इति कर्म व्युत्पत्त्या क्रियाशब्दो अत्र फलपरकः। तदुक्तं भर्तृहरिणा वाक्यपदीये क्रियायाः परिनिष्पत्तेर्यत् व्यापारात् विवक्ष्यते तदा तत्र करणं तत्सदा स्मृतम्। अधुना सूत्रार्थः विविच्यते। करणसंज्ञा विधायकं सूत्रमिदं। साधकतमं संज्ञे करणं संज्ञा। कारके इति अधिकारो विद्यते। साध्यते क्रियायाः फलसिद्धिः क्रियते अनेन तत्कारणं साधकम्। क्रिया संसिद्धौ इति धातुः सम्यक् सिद्धिकर्ता इति अर्थः। अथवा साध्नोति क्रियाफलं साक्षात् जनयते अनेन इति साधकम्। अतिसायने साधकं साधकतमम्। अतिसायने तमप्रत्ययः तेन साधकतमं प्रकृष्टोपकारकम् इति अर्थः। क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञां स्यात् इति सूत्रार्थः। कारकाधिकारात् क्रियासिद्धौ इत्यर्थः लब्धः। क्रियासिद्धौ अर्थात् फलसिद्धौ। फलसिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञं स्यात् इति सूत्रार्थः निष्पद्यते। प्रकृष्टोपकारकं कारकं करणसंज्ञम् इति उक्तं। तर्हि किं तावत् प्रकृष्टत्वम् इति प्रश्नः आगच्छति। अधुना प्रकृष्टत्वं निरूप्यते।
रामेण बाणेन हतो बाली इत्यत्र यदि रामः बाणसन्धानं न कुर्यात् तदा बालिवधो न संभवति। धनुषः विना बाणः न प्रसरेत्। यदि बाणः बलिनं स्पृशेत् तदा बालिवधो न स्यात्। इत्थं प्रकृष्ट उपकारकता राम धनुष बाणेषु त्रिषु वर्तते। अतएव कस्य करणसंज्ञा भवेत् इति जिज्ञासायां नागेशेन उक्तं यत् यद् व्यापार अव्यवधानेन क्रिया निष्पत्तिः तद् प्रकृष्टम् इति। अत्र बाणसन्धान अनन्तरं हनन क्रियायाः सिद्धिः जाता, अतः बाणस्य करणसंज्ञा भवति। तेन धनुषा बाणेन विद्यते इति वाक्यम् असाधु। अत्र धनुषः करणसंज्ञा न भवति, यद्यपि धनुः साधनं भवति, नास्ति तत्र सन्देहः, तथापि क्रियानिष्पत्तौ अव्यवधानत्वं तस्य नास्ति। अतः धनुषः बाणेन विद्यते इति प्रयोगः स्यात्। यदा बाणस्य विवक्षा न वर्तते तदा धनुषा विद्यते प्रयोग भवत्येव। एवं च धनुषः करणसंज्ञा सिद्ध्यति। अस्य सूत्रस्य उदाहरणं प्रदीयते। रामेण बाणेन हतो बाली इति उदाहरणम्। हनन क्रिया सिद्धौ स्वातंत्र्यात् रामः भवति कर्ता। प्राण वियोग रूप फल सिद्धौ प्रकृष्टोपकारकः बाणः। अतः बाणस्य करण संज्ञा। कर्तुः इष्टतमं कर्म बाली। तथा च कर्तृकरणयोः तृतीया इति सूत्रेण रामेण बाणेन उभयत्र तृतीया विभक्ति। हतः इत्यत्र कर्मण्यक्त प्रत्ययः। अतः कर्मणः उक्तत्वात् बाली इत्यत्र प्रथमा विभक्तिः। साधकतमं करणम् इति सूत्रे तमपग्रहणं कृतं पाणिनिना। तमपग्रहणं किमर्थम् इति शंका उत्थापिता दीक्षितेन सिद्धान्तकौमुद्यां। तस्य तमपग्रहणस्य किं प्रयोजनम् इति विषये विचारः क्रियते। साधकतमं करणं च पर्यायवाचकः शब्दः। साधनोति इति साधकं करणं, क्रियते अनेन इति करणं साधकम्। अत्र कारकाधिकारो वर्तते। करणम् इति महासंज्ञा। क्रियते अनेन इति विग्रहे क्रिधातोः करणे ल्युट् प्रत्यये करणम् इति रूपं निष्पन्नम्। करण शब्दस्य यो अर्थः साधक शब्दस्य सोऽपि अर्थः। करण शब्दस्य महासंज्ञया साधकत्वे लब्धे अर्थात उपकारकत्वे लब्धे साधक ग्रहणं व्यर्थम्। सूत्रे साधक ग्रहणं व्यर्थीभूय साधक पदं साधकतमार्थं बोधयति। अर्थात प्रकृष्टोपकारार्थं भविष्यति। एवं च साधकं करणम् इत्येवं सूत्रम् अस्तु तथा च सूत्रे तमपग्रहणं व्यर्थम् इति शंका आयाति। अत्र समाधानं क्रियते। सूत्रे तमपग्रहणस्य फलं गंगायां घोषः इत्यत्र सप्तमी विभक्ति रूपम। अस्य अयम् आशयो यत् यदि क्रियते अनेन इति करणम् इति व्युत्पत्त्या
महासंज्ञया साधकार्थः लभ्येत तर्हि आधारोऽधिकरणम् इति सूत्रेपि अधिकरणस्य महासंज्ञा स्वीकरणीया। अर्थात अधिक्रियते अस्मिन् इति व्युत्पत्त्या अधि उपसर्गात् क्री धातोः अधिकरणे अर्थे ल्युट् प्रत्यये आधार अर्थः लभ्यते। अत्रापि आधार पदम् आधारतमार्थं बोधयति। तेन सर्व अवयव व्याप्त्याधारस्य एव अधिकरण संज्ञा स्यात्। यथा तिलेषु तैलम सर्वस्मिन् आत्मा अस्ति इत्यादौ एव अधिकरण संज्ञा प्राप्नुयात्। परंतु गौणाधारे अधिकरण संज्ञा न प्राप्नोति। तथा च गंगायां घोषः गंगायां गावः इत्यत्र गंगा शब्दस्य अधिकरणत्वाभावेन सप्तमी नैव प्राप्नोति। साधकतमं करणम् इति सूत्रे तमपग्रहणात् न दोषः। यतोहि सूत्रे तमपग्रहणं व्यर्थीभूय ज्ञापयति यत् अस्मिन् कारकाधिकारे प्रकर्षार्थ प्रत्ययं विना शब्द सामर्थ्य गम्यार्थ प्रकर्षो नाश्रियते। अर्थात अन्वर्थ संज्ञा बललब्धार्थः नाश्रियते कारक प्रकरणे। तेन अस्मिन् सूत्रे साधक मात्र बोधकं साधक पदम गृहीतम। साधक पदम प्रकृष्टोपकारक परम न भवति। साधक तमार्थम न बोधयति। एवं च आधारोऽधिकरणम् इति सूत्रे आधार पदम न आधारतमार्थ बोध परम। एवं च सर्व अवयव व्याप्त्या यो हि आधारः तस्य अधिकरण संज्ञा इत्यर्थो न स्यात्। तथा च गौण मुख्य उभय विधौ आधारस्य अधिकरण संज्ञा भवति। तेन गंगायां घोषः इत्यत्र गौण आधारस्यापि अधिकरण संज्ञा सिद्ध्यति। तेन सप्तम्यधिकरणे इति सूत्रेण सप्तमी सिद्धा। गंगायां गावः इत्यपि उदाहरणं स्यात्। साधकतमं करणम् इति सूत्रे तमपः फलम् उपस्थाप्यते। साधकतमं करणम् इति सूत्रे तमपग्रहणस्य फलं तु धनुषो बाणेन वाली हतः इति। अत्र धनुः उपकारकं परन्तु प्रकृष्टोपकारकत्वाभावात् धनुषः करणसंज्ञा न भवति। बाणसन्धानमनन्तरमेव प्राणवियोगरूपस्य फलस्य निष्पत्तिः जाता। अतः प्रकृष्टोपकारकत्वं बाणे वर्तते न तु धनुषि। अतः बाणस्य एव करणसंज्ञा भवति। गंगायां घोषः इत्यत्र लक्षणा स्वीकरणीया। गंगायां घोषः इत्यत्र गंगायाः जलप्रवाहे घोषनिष्ठ आधेयता निरूपिता अधिकरणता न संभवति। अर्थात जलप्रवाहे घोषस्य अवस्थितिः न संभवति। अतः गंगायाः आधारत्वाभावात् अधिकरण संज्ञा न भवति। एवं च सप्तमी न प्राप्नोति। यदि गंगायाः तीरे घोषः इत्यर्थः करिष्यते तदा गंगायाम् इति नोत्पद्यते। अतः मुख्यार्थवादे लक्षणा इति लक्षणया गंगापदं तीरबोधकम्। अर्थात गंगापदं गंगा तीरे लाक्षणिकम्। जल रूपार्थस्य सामीप्य संबंधो
तीरेण सह वर्तते। अतः शक्य संबंध रूपा लक्षणा वर्तते। अथवा तीरधर्मस्य घोषाधारस्य अत्यंत सामीप्यात् प्रवाहे आरोपः नागेशमते तमपग्रहणस्य फलं प्रस्तूयते। यदि महासंज्ञया साधक शब्दस्य यद व्यापार अनंतर अव्यवधानेन फल उत्पादके शक्ति वर्तते, आधार पदम आधार तमार्थम बोधयति, तदा गंगायां घोषः इत्यादि प्रयोग साधनाय कारक प्रकरणे उद्देश्यवाचक पदे स्वरित्व प्रतिज्ञा करणीया। यथा आधारोधिकरणमिति सूत्रे आधारो भवति उद्देश्यवाचकं पदम, तत्र स्वरित्व प्रतिज्ञया स्वरितेन अधिकारः इति सूत्रस्य उपस्थितिः स्यात्। एवंच अधिकारः नाम किंचित अधिकं कार्यम्, अर्थात स्वरित निर्देशेन अधिकं कार्यं करणीयम्। तेन गौणाधारस्य मुख्याधारस्य च अधिकरण संज्ञा सिद्ध्यति। साधकतमं करणम् इति सूत्रे साधकतम शब्दे स्वरितत्व प्रतिज्ञा न कृता, यतोहि सूत्रे तमपग्रहणेन स्वरितत्वाभावो बोध्यते। एवंच व्यवधानेन फल उत्पादके करणत्व उपचारेण तृतीयांत प्रयोगस्य असाधुत्व बोधनम तमपग्रहणस्य प्रयोजनम। परंतु साधकतम सूत्रे तमपग्रहणस्य सामर्थ्यात् अन्यत्र सूत्रे स्वरितत्वं निर्दिष्टं न तु साधक शब्दे इति ज्ञाप्यते। अर्थात साधकतमं करणम् इति सूत्रे उद्देश्यवाचक शब्दे साधकतम पदे स्वरितत्व निर्देशः न कृतः इति नागेशस्य सिद्धान्तः। इत्थं तत्र तपग्रहणस्य फलं नागेशमते विविच्यते। अत्रार्थे भाष्य प्रमाणम् उपस्थाप्यते। स्वरितेन अधिकारः इति सूत्रभाष्ये एतत् स्पष्टम्। सर्वे अवयवाः यत्र व्याप्ताः तस्यैव आधारस्य अधिकरण संज्ञा स्यात्। यथा तिलेषु तैलं दध्नि सर्पिः इत्यादौ अधिकरण संज्ञा स्यात्। गंगायां गावः कूपे गर्गकुलम् इत्यत्र अधिकरण संज्ञा न स्यात् इति आशंक्य स्वरितेन अधिकं कार्यं भवति इत्यत्रापि सिद्धं भवति इति भाष्यकृता समाहितम्। इत्थं साधकतमं करणम् इति सूत्रस्य व्याख्यानं समाप्तम्। अधुना पाठस्य सारः उपस्थाप्यते। साधकतमं करणम् इति करणसंज्ञा विधायकं सूत्रं। साधकतमं संज्ञे करणं संज्ञा। अतिसायने साधकं साधकतमं तम प्रत्ययः प्रकृष्टोपकारकम् इति अर्थः। फलसिद्धौ क्रियासिद्धौ प्रकृष्टोपकारकं करणसंज्ञं स्यात्। रामेण बाणेन हतो बाली इति वाक्ये बाणस्य प्रकृष्टोपकारकत्वात् करणसंज्ञा। सूत्रे तमपग्रहणात् धनुषो बाणेन विद्यते इति वाक्ये धनुषः करणसंज्ञा न भवति। यद्यपि प्राणवियोगे धनुः उपकारकं तथापि तस्य प्रकृष्टोपकारकत्वाभावात् करणसंज्ञा न भवति। क्रियते अनेन इति करणं महासंज्ञया अयम् अर्थः आगच्छति। अधिक्रियते अस्मिन् इति अधिकरणं महासंज्ञया अयम् अर्थः। साधकतम सूत्रे
तमपग्रहणम व्यर्थम। कारकाधिकारे प्रकर्षार्थ प्रत्ययम विना शब्द सामर्थ्य गम्यार्थ प्रकर्षो नाश्रियते। तेन गौणाधारस्यापि अधिकरण संज्ञा सिद्धा। कारक प्रकरणे उद्देश्यवाचक पदे स्वरितत्व प्रतिज्ञा करणीया। अधिकम कार्यम अधिकारः। साधकतम सूत्रे स्वरितत्वम न निर्दिष्टम अतः तमग्रहणम कृतम इति सम।